नमो नमः। षष्ठकक्ष्यायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। अधुना वयं षष्ठं पाठं पठामः। पाठस्य नाम अस्ति समुद्रतटः। पूर्वतनभागे तृतीया विभक्तिं पठितवन्तः, यथा अकारान्तपुंलिङ्गे चमसेन सुधाखण्डेन इत्यादि। आकारान्तस्त्रीलिङ्गे दोलया नौकया इत्यादि। अकारान्त नपुंसकलिङ्गे पुष्पेण यानेन इत्यादि। अधुना चतुर्थी विभक्तिं पठामः। एतानि वाक्यानि पश्यन्तु। माता बालकाय दुग्धं ददाति, अनुजा अग्रजाय मधुरं ददाति, जनकः पुत्राय धनं यच्छति। पश्यन्तु अत्र बालकाय अग्रजाय पुत्राय इति चतुर्थी विभक्ति रूपाणि सन्ति। अत्र अन्ते आय इति श्रूयते। अकारान्त पुल्लिङ्ग चतुर्थी विभक्ति एकवचनस्य अन्ते आय भवति। बालक इति शब्दस्य चतुर्थी विभक्ति रूपम् अस्ति बालकाय। पुत्र इति शब्दस्य चतुर्थी विभक्ति रूपम् अस्ति पुत्राय। एतानि अकारान्त पुंलिङ्ग चतुर्थी विभक्ति एकवचन रूपाणि सन्ति। अधुना अकारान्त पुंलिङ्गस्य चतुर्थी विभक्तेः सर्वाणि रूपाणि पश्यामः। यथा बालक शब्दस्य बालकाय बालकाभ्यां बालकेभ्यः, अनुज शब्दस्य अनुजाय अनुजाभ्यां अनुजेभ्यः, पुत्र शब्दस्य पुत्राय पुत्राभ्यां पुत्रेभ्यः। अत्र अन्ते आय आभ्यां एभ्यः इति श्रूयते। अधुना द्विवचने बहुवचने च वाक्यप्रयोगं पश्यामः। यथा द्विवचने महिला बालकाभ्यां जलं ददाति, महिला काभ्यां जलं ददाति, महिला बालकाभ्यां जलं ददाति। वितारकः ग्राहकाभ्यां खाद्यं वितरति, वितारकः काभ्यां खाद्यं वितरति, वितारकः ग्राहकाभ्यां खाद्यं वितरति। बहुवचने अर्चकः भक्तेभ्यः प्रसादं वितरति, अर्चकः केभ्यः प्रसादं वितरति, अर्चकः भक्तेभ्यः प्रसादं वितरति। गुरुः शिष्येभ्यः विद्यां यच्छति, गुरुः केभ्यः विद्यां यच्छति, गुरुः शिष्येभ्यः विद्यां यच्छति। चतुर्थी विभक्त्यर्थं के प्रश्नवाचकाः सन्ति इति पठामः। कस्मै काभ्यां केभ्यः। धनिकः कस्मै धनं यच्छति, धनिकः याचकाय धनं यच्छति, धनिकः काभ्यां धनं यच्छति, धनिकः याचकाभ्यां धनं यच्छति, धनिकः केभ्यः धनं यच्छति, धनिकः याचकेभ्यः धनं यच्छति। एतावत् पर्यन्तम् अकारान्त पुंलिङ्गस्य चतुर्थी विभक्तिः पठिता। अधुना आकारान्त स्त्रीलिङ्गस्य चतुर्थी विभक्तिं पठामः। एतानि वाक्यानि पश्यन्तु। कृष्णः राधायै वेणुं ददाति, शिक्षकः छात्रायै पुस्तकं यच्छति, बालकः शिक्षिकायै उपहारं ददाति। पश्यन्तु अत्र राधायै छात्रायै शिक्षिकायै इत्यत्र चतुर्थी विभक्तिः अस्ति। एतेषाम् अन्ते आयै इति श्रूयते। आकारान्त स्त्रीलिङ्ग चतुर्थी विभक्ति एकवचनान्ते आयै इति भवति। यथा राधा इति शब्दस्य चतुर्थी विभक्ति रूपम् अस्ति राधायै, छात्रा इति शब्दस्य चतुर्थी विभक्ति रूपम् अस्ति छात्रायै, शिक्षिका इति शब्दस्य चतुर्थी विभक्ति रूपम् अस्ति शिक्षिकायै। एतानि आकारान्त स्त्रीलिङ्गस्य चतुर्थी विभक्ति एकवचन रूपाणि सन्ति। अधुना आकारान्त स्त्रीलिङ्गस्य चतुर्थी विभक्तेः सर्वाणि रूपाणि पश्यामः। यथा राधा शब्दस्य राधायै राधाभ्यां राधाभ्यः,
छात्रा शब्दस्य छात्रायै छात्राभ्यां छात्राभ्यः, शिक्षिका शब्दस्य शिक्षिकायै शिक्षिकाभ्यां शिक्षिकाभ्यः। अत्र अन्ते आयै आभ्याम् आभ्यः इति श्रूयते। अधुना द्विवचने बहुवचने च वाक्यप्रयोगं पश्यामः। यथा द्विवचने पिता बालिकाभ्यां मोदकं ददाति, बालकः शिक्षिकाभ्याम् उपहारं ददाति। बहुवचने शिक्षिका छात्राभ्यः पुस्तकानि यच्छति, नेता महिलाभ्यः वस्त्राणि वितरति। चतुर्थी विभक्त्यर्थं स्त्रीलिङ्गे के प्रश्नवाचकाः सन्ति इति पश्यामः। कस्यै काभ्यां काभ्यः। उदाहरणम्: शिक्षकः कस्यै पुस्तकं ददाति, शिक्षकः छात्रायै पुस्तकं ददाति। शिक्षकः काभ्यां पुस्तकं ददाति, शिक्षकः छात्राभ्यां पुस्तकं ददाति। शिक्षकः काभ्यः पुस्तकं ददाति, शिक्षकः छात्राभ्यः पुस्तकं ददाति। एतावत्पर्यन्तम् आकारान्त स्त्रीलिङ्ग शब्दानां चतुर्थी विभक्तिः पठिता। अधुना अकारान्त नपुंसकलिङ्ग शब्दानां चतुर्थी विभक्तिं पठामः। अधुना एतानि वाक्यानि पश्यन्तु। छात्रा ज्ञानाय पठति, कलहः फलाभ्यां प्रचलति, कृष्णः मित्रेभ्यः नवनीतं वितरति। पश्यन्तु अत्र ज्ञानाय इति एकवचने, फलाभ्याम् इति द्विवचने, मित्रेभ्यः इति बहुवचने। अकारान्त नपुंसकलिङ्गस्य चतुर्थी विभक्तौ एकवचनान्ते आय, द्विवचनान्ते आभ्यां, बहुवचनान्ते एभ्यः इति भवति। यथा ज्ञान शब्दस्य चतुर्थी विभक्ति एकवचनरूपम् अस्ति ज्ञानाय, फल इति शब्दस्य चतुर्थी विभक्ति द्विवचनरूपम् अस्ति फलाभ्यां, मित्र इति शब्दस्य चतुर्थी विभक्ति बहुवचनरूपम् अस्ति मित्रेभ्यः। अधुना चतुर्थी विभक्तेः सर्वाणि रूपाणि पश्यामः। यथा ज्ञानाय ज्ञानाभ्यां ज्ञानेभ्यः, फलाय फलाभ्यां फलेभ्यः, मित्राय मित्राभ्यां मित्रेभ्यः। अवधानेन पश्यन्तु। अकारान्त पुंलिङ्ग शब्दानां चतुर्थी विभक्ति रूपाणि यथा सन्ति तथैव अकारान्त नपुंसकलिङ्ग शब्दानां चतुर्थी विभक्ति रूपाणि भवन्ति। तेषाम् अन्ते आय आभ्याम् एभ्यः इति श्रूयते। यथा पुंलिङ्गे बालकाय बालकाभ्यां बालकेभ्यः, नपुंसकलिङ्गे पुष्पाय पुष्पाभ्यां पुष्पेभ्यः। चतुर्थी विभक्तिः कुत्र उपयुज्यते? यत्र दानार्थः, इच्छार्थः, प्रसिद्धि अर्थः, नमः इति भवति तत्र चतुर्थी विभक्तिः भवति। यथा माता बालकाय दुग्धं ददाति, माता कस्मै दुग्धं ददाति? माता बालकाय दुग्धं ददाति। अत्र ददाति इति दानार्थकं क्रियापदम् अस्ति, अतः बालकाय इत्यत्र चतुर्थी विभक्तिः अस्ति। समुद्रतटे जनाः पर्यटनाय आगच्छन्ति। समुद्रतटे जनाः किमर्थम् आगच्छन्ति? समुद्रतटे जनाः पर्यटनाय आगच्छन्ति। पर्यटनाय अर्थात् पर्यटनस्य निमित्तम्। अत्र पर्यटनम् इति निमित्तम् अस्ति, अतः पर्यटनाय इत्यत्र चतुर्थी विभक्तेः प्रयोगः अस्ति। एवमेव यत्र इच्छार्थः अस्ति तत्र चतुर्थी विभक्तिः अपेक्षिता भवति। यथा कृष्णाय नवनीतं रोचते, गणेशाय मोदकं रोचते, बालकाय पयोहिमं रोचते। रोचते इत्युक्ते प्रियं भवति इति अर्थः। रोचते इति इच्छासूचकं क्रियापदम्, अतः अस्मिन् वाक्ये चतुर्थी विभक्तेः प्रयोगः भवति। कृष्णाय
गणेशाय बालकाय इत्यत्र चतुर्थी विभक्तिः अस्ति। तथैव प्रसिद्धिः इति यत्र भवति तत्र चतुर्थी विभक्तिः भवति। यथा सचिनः क्रिकेट् क्रीडनाय प्रसिद्धः अस्ति, नागपुरं नारङ्गफलाय प्रसिद्धम् अस्ति, काश्मीरं सेवफलाय प्रसिद्धम् अस्ति। अत्र क्रीडनाय, नारङ्गफलाय, सेवफलाय इत्यत्र चतुर्थी विभक्तेः प्रयोगः अस्ति। नमः यत्र भवति तत्र चतुर्थी विभक्तिः भवति। यथा कृष्णाय नमः, रामाय नमः, महापुरुषेभ्यः नमः। अत्र नमः इति पदम् अस्ति, अतः कृष्णाय, रामाय, महापुरुषेभ्यः इत्यत्र चतुर्थी विभक्तेः प्रयोगः अस्ति। एवं यत्र दानार्थः, इच्छार्थः, रोचते, प्रसिद्धः, नमः इति भवति तत्र चतुर्थी विभक्तेः प्रयोगः भवति। चतुर्थी विभक्त्यर्थं प्रश्नवाचकाः सन्ति। कस्मै, काभ्यां, केभ्यः इति पुंलिङ्गे, कस्यै, काभ्यां, काभ्यः इति स्त्रीलिङ्गे, कस्मै, काभ्यां, केभ्यः इति नपुंसकलिङ्गे। पठिताः अंशाः सन्ति। अकारान्त पुंलिङ्ग शब्दानां चतुर्थी विभक्ति रूपाणि बालकाय, बालकाभ्यां, बालकेभ्यः, अनुजाय, अनुजाभ्यां, अनुजेभ्यः इत्यादीनि। आकारान्त स्त्रीलिङ्ग शब्दानां चतुर्थी विभक्ति रूपाणि शिक्षिकायै, शिक्षिकाभ्यां, शिक्षिकाभ्यः, छात्रायै, छात्राभ्यां, छात्राभ्यः इत्यादीनि। अकारान्त नपुंसकलिङ्ग शब्दानां चतुर्थी विभक्ति रूपाणि फलाय, फलाभ्यां, फलेभ्यः, मित्राय, मित्राभ्यां, मित्रेभ्यः इत्यादीनि। प्रश्नवाचकाः कस्मै, काभ्यां, केभ्यः इत्यादयः। एतावता षष्ठपाठस्यान्तर्गतः चतुर्थी विभक्ति विषयः पठितः। अग्रिमभागे पुनर्मिलामः। धन्यवादः।